ॐ श्री अन्नपूर्णेश्वर्यै नमः। अथ श्री अन्नपूर्णास्तुतिः। नित्यानन्दकरी वराभयकरी सौन्दर्यरत्नाकरी निर्धूताखिलघोरपापनिकरी प्रत्यक्षमाहेश्वरी प्रालेयाचल वंशपावनकरीं काशीपुराधीश्वरीं भिक्षां देहि कृपावलम्बनकरी मातान्नपूर्णेश्वरीं भिक्षां देहि कृपावलम्बनकरी मातान्नपूर्णेश्वरीं नानारत्नविचित्रभूषणकरी हेमाम्बराडम्बरीं मुक्ताहारविलम्बमानविलसत् वक्षोजकुम्भान्तरीं काश्मीरागरुवासिताङ्गरुचिरा काशीपुराधीश्वरीं भिक्षां देहि कृपावलम्बनकरी मातान्नपूर्णेश्वरीं भिक्षां देहि कृपावलम्बनकरीं मातान्नपूर्णेश्वरीं योगानन्दकरी रिपुक्षयकरीं धर्मैकनिष्ठाकरीं चन्द्रार्कानलभासमानलहरीं त्रैलोक्यरक्षाकरीं सर्वैश्वर्यकरी तपःफलकरीं काशीपुराधीश्वरीं भिक्षां देहि कृपावलम्बनकरीं मातान्नपूर्णेश्वरीं भिक्षां देहि कृपावलम्बनकरीं मातान्नपूर्णेश्वरीं कैलासाचलकन्दरालयकरी गौरी ह्युमाशाङ्करीं कौमारी निगमार्थगोचरकरी ह्योङ्कारबीजाक्षरीं मोक्षद्वारकवाटपाटनकरी काशीपुराधीश्वरीं भिक्षां देहि कृपावलम्बनकरी मातान्नपूर्णेश्वरीं भिक्षां देहि कृपावलम्बनकरी मातान्नपूर्णेश्वरीं दृश्यादृश्यविभूतिवाहनकरी ब्रह्माण्डभाण्डोदरीं लीलानाटकसूत्रखेलनकरीं विज्ञानदीपाङ्कुरीं श्रीविश्वेशमनप्रसादनकरी काशीपुराधीश्वरीं भिक्षां देहि कृपावलम्बनकरी मातान्नपूर्णेश्वरीं भिक्षां देहि कृपावलम्बनकरीं मातान्नपूर्णेश्वरीं आदिक्षान्त समस्तवर्णनकरी शम्भुप्रिया शाङ्करीं काश्मीरत्रिपुरेश्वरी त्रिनयनीं विश्वेश्वरी शर्वरीं स्वर्गद्वारकवाटपाटनकरी काशीपुराधीश्वरीं भिक्षां देहि कृपावलम्बनकरी मातान्नपूर्णेश्वरीं भिक्षां देहि कृपावलम्बनकरी मातान्नपूर्णेश्वरीं उर्वी सर्वजनेश्वरी जयकरी माता कृपासागरी नारी नीलसमानकुन्तलधरी नित्यान्नदानेश्वरीं साक्षान्मोक्षकरी सदा शुभकरीं काशीपुराधीश्वरीं भिक्षां देहि कृपावलम्बनकरी मातान्नपूर्णेश्वरीं भिक्षां देहि कृपावलम्बनकरी मातान्नपूर्णेश्वरीं देवी सर्वविचित्ररत्नरुचिरा दाक्षायणी सुन्दरी
वामास्वादुपयोधरा प्रियकरीं सौभाग्यमाहेश्वरीं भक्ताभीष्टकरी सदा शुभकरीं काशीपुराधीश्वरीं भिक्षां देहि कृपावलम्बनकरी मातान्नपूर्णेश्वरीं भिक्षां देहि कृपावलम्बनकरी मातान्नपूर्णेश्वरीं चन्द्रार्कानलकोटिकोटिसदृशीं चन्द्रांशुबिम्बाधरीं चन्द्रार्काग्निसमानकुण्डलधरीं चन्द्रार्कवर्णेश्वरीं मालापुस्तकपाशसाङ्कुशधरीं काशीपुराधीश्वरीं भिक्षां देहि कृपावलम्बनकरीं मातान्नपूर्णेश्वरीं भिक्षां देहि कृपावलम्बनकरी मातान्नपूर्णेश्वरीं क्षत्रत्राणकरी महाभयकरी माता कृपासागरी सर्वानन्दकरी सदाशिवकरी विश्वेश्वरी श्रीधरी दक्षाक्रन्दकरी निरामयकरीं काशीपुराधीश्वरीं भिक्षां देहि कृपावलम्बनकरीं मातान्नपूर्णेश्वरीं भिक्षां देहि कृपावलम्बनकरी मातान्नपूर्णेश्वरीं अन्नपूर्णे सदापूर्णे शङ्करप्राणवल्लभे ज्ञानवैराग्यसिद्ध्यर्थं भिक्षां देहि च पार्वती माता च पार्वती देवी पिता देवो महेश्वरः बान्धवाः शिवभक्ताश्च स्वदेशो भुवनत्रयम् इति श्री शङ्कराचार्यविरचिता श्री अन्नपूर्णा स्तुतिः सम्पूर्णा।